अस्मद्गुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय श्रीमते नमः। रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। नमो नमः। एकादशवर्गस्य पाठ्यग्रन्थे दर्शनं 1 इति प्रथमग्रन्थः। तत्र पञ्चमः पाठः। तर्कसङ्ग्रहे पदार्थविवेचनम्। समवायः। तत्र समवायपदार्थस्य परिचयः विषयः। प्रस्तावना अस्माभिः पठिता इति मन्ये। पठितम्। एवं तर्हि पठतु। प्रस्तावना एवञ्च पदार्थशब्दार्थविचारः इति एतद्वयमपि पठतु। तर्कसङ्ग्रहकारैः पदार्थाः सप्तधा विभाजिताः। तर्कालङ्काराः सामान्यतया पदार्थो द्विविधः, भावः अभावश्च। भावः षड्विधः, द्रव्यगुणकर्म सामान्यविशेषसमवायभेदात्। अभावः द्विविधः, संसर्गाभावः अन्योन्याभावश्च। आद्यः त्रिविधः, प्रागभावः प्रध्वंसाभावः अत्यन्ताभावश्च इति पदार्थनिरूपणं कुर्वते। पदार्थशब्दविचारः। पदस्य अर्थः पदार्थः इति व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणम् इति लभ्यते। गत्यर्थके ज्ञानार्थके वा ऋ धातोः थ प्रत्ययेन अर्थशब्दस्य व्युत्पत्तिः। पृच्छन्ति इन्द्रियाणि यं स अर्थः। इन्द्रियानुभवयोग्यः ज्ञेयः अभिधेयो वा। तस्मात् पदार्थ इत्यनेन पदसम्बन्ध्यभिधेयविषयत्वस्य लाभे अपि पदसम्बन्धित्वांशस्य अव्यावर्तकत्वात् अभिधेयत्वमात्रं पदार्थलक्षणम्। एवं च वाच्यत्वम् अभिधेयत्वं ज्ञेयत्वं ज्ञानविषयत्वं प्रमितिविषयत्वं वा पदार्थलक्षणम्। प्रमितिविषयाः पदार्थाः इति सप्तपदार्थ्यां यस्य कस्यापि पुरुषस्य ईश्वरस्य वा यः ज्ञानविषयो भवितुम् अर्हति सः पदार्थः इत्युच्यते। वैशेषिकनये षड् भावपदार्थाः एकश्च अभावपदार्थः इति अ, सप्तपदार्थाः स्वीकृताः। तथा च उक्तं तर्कसङ्ग्रहे द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति। नव्यन्यायमते एते एव सप्तपदार्थाः अङ्गीकृताः। प्राचीनन्याये तु षोडशपदार्थाः स्वीकृताः। तथा च उक्तं न्यायदर्शने गौतममुनिना प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयवादजल्पवितण्डा हेत्वाभासच्छलजातिनिग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः। एते षोडशपदार्थाः वैशेषिकैः स्वीकृतेषु सप्तपदार्थेषु एव अन्तर्भवन्ति इति नवीनानाम् अभिप्रायः। प्रकारकजिज्ञासां प्रति सामान्यधर्मज्ञानस्य हेतुत्वेन सामान्यलक्षणकथनानन्तरमेव विशेषविभागो युक्त इति अभिप्रेत्य पदार्थशब्दस्य व्युत्पत्तिद्वारा सामान्यलक्षणम् आविष्करोति पदस्य अर्थः इति। एतावत्पर्यन्तं पठितं वा? पठितम्। हा? तो इदानीम् इतः अग्रे पाठनीयम्। समवायपदार्थस्य पाठनं करणीयम्। कुत्र आगच्छति तत् अग्रे? 21तमं पृष्ठम्। हा, तर्हि तावत्पर्यन्तं पठतु। तर्हि तावत्पर्यन्तं ज्ञायते वा इति अवगन्तव्यम्। हम्म। हा। सप्तपदार्थ सप्त सप्तपदार्थानां परिचयः। यद् इदानीम् एतत् पेराग्राफ् द्वये यत् पठितं तदिदानीम् अवगतं वा? कुत्रापि सन्देहः अस्ति? तत्र पदार्थविचारः वर्तते। तत्र अन्तिम लाइन् विशेषधर्मप्रकारकजिज्ञासां प्रति सामान्यधर्मज्ञानस्य हेतुत्वेन सामान्यलक्षणकथनानन्तरमेव विभागो युक्त इति अभिप्रेत्य पदार्थशब्दस्य व्युत्पत्तिद्वारा सामान्यलक्षणम् आविष्करोति पदस्य अर्थ इति। हम्म। तद् न ज्ञातम्। तत्र हा,
पदस्य अर्थः पदार्थः इति व्युत्पत्त्या पदस्य अर्थः कः भवति? पदार्थः भवति। तर्हि पदार्थाः कति इति वक्तव्यम्। सप्त। ते के इति च दर्शनीयम्। तत्पूर्वं ते पदार्थाः सप्त भवन्ति, द्रव्यं गुणः कर्म इत्यादि रूपेण। तदानीं एते पदार्थाः पदार्थस्य विभागेन आगताः। तर्हि तत्पूर्वं किन्नाम पदार्थः इति ज्ञातव्यं खलु। तदा तद् ज्ञायते चेदेव तद्विशेषजिज्ञासा भवति। द्रव्यम् इत्येव न ज्ञायते चेत् द्रव्यं कतिविधम् इति उच्यते वा इति पृच्छ्यते वा? न पृच्छ्यते, न जिज्ञास्यते। यदि मनुष्यः इत्यस्य को अर्थः इति जानाति चेत् अनन्तरं मनुष्याः कतिविधाः इति जिज्ञासा उदेति। पुस्तकम् इति चेत् किम् इति ज्ञायते चेदेव पुस्तकानि कतिविधानि इत्येवं रूपेण भवति। अतः विशेषधर्मजिज्ञासां प्रति सामान्यधर्मजिज्ञासा कारणम्। तो तर्हि पदार्थः नाम कः इत्येव न गम्यते, न ज्ञायते। तर्हि विशेषविचारः कथं युज्यते? यतोहि मूलग्रन्थे साक्षात् द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः पदार्थाः इत्येव उच्यते। तत्पूर्वं किन्नाम पदार्थः इति नोच्यते। तदेव द्रव्याणि कति इति पृच्छामः चेत् पृथिवी आपः तेजः इत्यादि रूपेण उच्यते। तत्र आदौ पृथिवी का इति चेत् पृथिव्याः लक्षणम् उक्त्वा अनन्तरं पृथिवी द्विविधा नित्या अनित्या च इति उच्यते। तर्हि सामान्यलक्षणं तु ज्ञातव्यं खलु। इति चेत् पदार्थशब्दे एव सामान्यलक्षणम् अवगतं भवति, परन्तु व्युत्पत्त्या अवगन्तव्यम्। पदस्य अर्थः पदार्थः। तर्हि पदार्थत्वं पदार्थसामान्यलक्षणं, पदसम्बन्धि अर्थवत्वं पदार्थसामान्यलक्षणं, पदबोध्यत्वं पदार्थसामान्यलक्षणं, पदेन अभिधेयत्वं पदार्थसामान्यलक्षणम् इति एवं रूपेण तत् आदावेव व्युत्पत्त्या अवगन्तुं शक्यते। आदौ सामान्यलक्षणम् आविष्करोति पदस्य अर्थः पदार्थः इति। तत् किमर्थमिति चेत् विशेषप्रकारजिज्ञासां प्रति सामान्यधर्मज्ञानस्य हेतुत्वात् एवम्। अतः सामान्यलक्षणम् उच्यते चेदेव विशेषलक्षणे जिज्ञासा उदेति। नाम पदार्थस्य सामान्यलक्षणं ज्ञातं भवति चेदेव पदार्थविषयकविशेषजिज्ञासा नाम पदार्थप्रकारजिज्ञासा। कति पदार्थाः, तेषां लक्षणं किम् इति जिज्ञासा तदनन्तरमेव भवति। अतः आदौ एव पदस्य अर्थः पदार्थः इति व्युत्पत्तिद्वारा सामान्यलक्षणम् आविष्करोति। पदार्थत्वं पदार्थसामान्यलक्षणं तत्तु पदस्य अर्थः पदार्थः इत्याकारकव्युत्पत्त्या विवेचनं क्रियते चेदेव उपलब्धं भवति इति तत्र दर्शयति इत्यभिप्रायः। तदर्थमेव आदौ तत्र आविष्करोति इति पदस्य अर्थः इत्यारब्धम् इत्यभिप्रायः। हाँ, अग्रे पठतु। यत्र सन्देहो भवति तत्रैव पुनः अवरुद्ध्य प्रष्टव्यम्। सप्तपदार्थानां परिचयः।
सर्वेषां पदार्थानां यथा यथम् उक्तेषु अन्तर्भावात् सप्तपदार्थाः इति सिद्धम्। सर्वेषां न्यायदर्शनस्य आदिमे सूत्रे प्रोक्तानां तत्र प्रमाणप्रमेयानाम् इत्यर्थः। मूलं मूलं किं तत् मूलं न्यायबोधिनी खलु आम्। हा। अ, न्यायबोधिनी वा पदकृत्यं तत्तु अहं न जानामि, परन्तु अत्र तर्कसङ्ग्रहस्य मूलम्। ओके ओके तर्कसङ्ग्रहस्य मूलं सर्वेषां न्यायदर्शनस्य आदिमे सूत्रे प्रोक्तानां प्रमाणप्रमेयादीनाम् इत्यर्थः। तेषां षोडशपदार्थानाम् उक्तेषु पदार्थेषु यथा योग्यं समावेशः भवति, तस्मात् सिद्धं सप्त एव पदार्थाः इति। हम्म पदार्थज्ञानस्य परमप्रयोजनं मोक्ष इति आमनन्ति। स च मोक्षः आत्यन्तिक एकविंशति दुःखध्वंसस्वरूपः। मूलं हम्म द्रव्यं तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नमैव। द्रव्यत्वजातिमत्वं गुणवत्वं समवायिकारणत्वं वा द्रव्यसामान्यलक्षणम्। पृथिवी च आपश्च तेजश्च वायुश्च आकाशञ्च कालश्च दिक् च आत्मा च मनश्च इति द्रव्यम् इति। जाति एकवचनं तेन जात्येकवचनं तेन द्रव्यत्वं पृथिवीत्वादि नवो नवोपा नवोपाद्यन्त नवोपाद्यन्यतम नवोपाधि अन्यतमव्याप्यम् इति लभ्यते। नवोपाधि इति महाप्राणं स्यात् तत्र नव उपाधि खलु ಇದೆ नवोपाधि अन्यतमव्याप्तम्। पृथिवीत्वादि नवोपाध्यन्यतमव्याप्यम् मूलं गुणः रूपरसगन्धस्पर्शसङ्ख्यापरिमाणपृथक्त्वसंयोगविभाग परत्वापरत्व गुरुत्वद्रवत्व स्नेहशब्दबुद्धिस्वदुःखेच्छाद्वेषप्रयत्नधर्माधर्मसंस्काराश्चतुर्विंशतिर्गुणाः। द्रव्यकर्मभिन्नत्वे सति सामान्यवान् गुणः गुणत्वजातिमत्वं वा। मूलं कर्म उत्क्षेपणापक्षेपणा कुञ्चन प्रसारणगमनानि पञ्चकर्माणि। कर्म इति लक्ष्यं शेषं लक्षणम्। विभिन्ने परमाणुद्वये अदृष्टत्वात् क्रिया जायते, तया द्व्येणुकस्य द्रव्यस्य कारणीभूत दृष्टात् हैं? विभिन्ने विभिन्ने परमाणुद्वये अदृष्टवशात् हा, क्रिया अदृष्टवशात् अदृष्टवशात् क्रिया जायते, तया द्व्यणुकस्य द्रव्यस्य कारणीभूतः परमाणुद्वयसंयोगो भवति। तस्य असमवायिकारणं सा क्रिया एव इति। संयोगभिन्नत्व ज्ञातं वा ज्ञातुम् हम्म, संयोगभिन्नत्वे सति संयोगसमवायिकारणं कर्म कर्मत्वजातिमत् वा कर्मत्वजातिमत्वं वा अ, भ्रमणादीनाम् अपि गमने एव अन्तर्भावात् न पञ्चत्वविरोधः पञ्चविधविरोधः पञ्चविधत्वविरोधः। मूलं सामान्यं सामान्यं द्विधं परमपरं चेति। नित्यम् एकम् अनेकानुगतं सामान्यं द्रव्यगुणकर्मवृत्ति परं सत्ता अपरं द्रव्यत्वादि। तदेव सामान्यं यद् नित्यम् अनेकपदार्थेषु समवायसम्बन्धेन वर्तमानं च तस्य च लक्षणम् इदं। नित्यत्वे सति अनेकसमवेतत्वम्। नित्यत्वविशेष विशेषणा विशेषणानुपादाने अनेकसमवेतत्वस्य संयोगादौ सत्वात् अतिव्याप्तिः तद्वारणाय अनेकसमवेतत्वं। सामान्यं जातिः द्रव्यगुणकर्मसु वर्तते। मूलं विशेषः नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव। विशेषः स्वतन्त्रः पदार्थः इति वैशेषिकाः मन्वते। विशे विशेषपदार्थस्वीकारेणैव कणादप्रवर्तितदर्शनं वैशेषिकसंज्ञाभिधेयं भवति इति प्रसिद्धम्। विशेषा नाम नित्यद्रव्याणां परस्परव्यावर्तका परस्परभेदसाधकाः वा। तदुक्तम् अन्नं भट्टपादैः नित्यद्रव्यवृत्तयो अ, व्यावर्त व्याव व्यावर्तका विशेषा इति। पार्थिव जालीय तैजस
वायवीय परमाणवः आकाशकालदिक् आत्मा मनांसि च नित्यद्रव्याणि तेषु प्रत्येकं पृथक् पृथक् वर्तमानाः तेषां परस्परभेदसाधकाश्च विशेषाः इत्यर्थः अन्त्यो नित्यद्रव्यवृत्तिर्विशेषः परिकीर्तितः इति विशेषलक्षणं कृतं विश्वनाथपादैः अन्ते अवसाने महाप्रलये अपि वर्तन्त इति अन्त्या इति व्युत्पत्त्या अन्त्यत्वं नित्यवत्वम् उत्पत्तिरहितत्वे सति विनाशरहितत्वं तथा च नित्यत्वे सति नित्यद्रव्यवृत्तित्वं विशेषत्वम् इति विशेषलक्षणं पर्यवसितम् विशेषस्य स्वतो व्यावर्तकत्वात् तत्र जातिः न स्वीक्रियते जातिर्नाम व्यक्तिभेदानुपामिका पामिका पाप व्यक्तिभेदानुमापिका व्यावर्तिका वा अतः विशेष विशे विशेषत्वजातिस्वीकारे तया एव जात्या विशेषाणां भेदानुमापकत्वं व्यावर्तनं वा वाच्यम् विशेषत्वजात्या विशेषाणां भेदानुपाकत्वे च विशेषाणां हम्म विशेषाणां भेदानुमापकत्वे भेदानुमापकत्वे च विशेषाणां स्वव्यावर्तकत्व स्वव्यावर्तकत्व स्वरूपहानिः विशेषाणां स्वव्यावर्तकत्व भङ्गस्य स्वतो व्यावर्तकत्वरूप स्वरूपहानिप्रसङ्गात् न न तत्र न तस्य पूर्वं विशेषाणां स्वव्यावर्तकत्वभङ्गः स्यात् भङ्गः स्यात् अतः स्वतो व्यावर्तकत्वरूप स्वतो व्यावर्तकत्वरूप स्वरूपहानिप्रसङ्गात् विशेषत्वजातिः न स्वीक्रियते तदनन्तरं विशेषे विशेषत्वं जातिः इति भवति चेत् विशेषस्य स्वरूपहानिः जातिबाधकसङ्ग्रहः इत्येवं रूपेण आगच्छति नित्यत्वे सति अनेकसमवेतत्वं जातेः लक्षणं जातिः स एव भवति यः नित्यः एवञ्च अनेकेषु समवायसम्बन्धेन विद्यमानः यद्यपि विशेषपदार्थाः अनेके अनन्ताः विशेषत्वं विशेषेषु अनन्तेषु वर्तते इत्यपि वक्तुं शक्यते यत् विशेषत्वं धर्मः सः समवायसम्बन्धेनैव वर्तते इत्यपि वक्तुं शक्यते परन्तु यदि विशेषत्वं जातिः इति उच्यते तर्हि स्वरूपहानिः भवति स्वस्य यत् रूपं स्वरूपं स्वस्य यत् रूपं तत् भग्नं भवति नित्याः अनेकसमवेताः जातयः परन्तु तद्विना जातिबाधक षड्जातिबाधकरहिताश्च भवेयुः तन्मध्ये अन्यतमः रूपहानिः अत्र यद्यपि नित्यत्वे सति अनेकसमवेतत्वं वक्तुं शक्यते परन्तु स्वरूपहानिर्भवति स्वस्य रूपस्य हानिः स्वस्य रूपं किं विशेषस्य स्वतो व्यावर्तकत्वं तस्य व्यावृत्त्यर्थं परिचयार्थम् अन्यस्य आवश्यकता नास्ति यथा दीपः स्वप्रकाशः स्वतो व्यावर्तकः अपने को स्वयं प्रदर्शन करवाता है दूसरे से अलग करवा के हमको दर्शाता है यह स्वतो व्यावर्तकत्व का स्वरूप व्यावर्तकम नाम किम व्यावृत्ति साधनम साधकम इत्यर्थः व्यावर्त्य दर्शयति यत् तत् व्यावर्तकम तो विशेष स्वतो व्यावर्तक है कैसे दीप जैसा
दीप का दर्शन के लिए, समझने के लिए दूसरा दीप का जरूरत नहीं है। वो दीप ऐसा है कि स्वयं अपने को भी दिखाता है, स्वयं अपने को भी दिखाते हुए हुए जो स्वयं दिख नहीं सकते हैं उसको भी दिखाता है। वो दीप का स्वरूप है, इसलिए वो स्वप्रकाश है, वो स्वतो व्यावर्तक है। ऐसा विशेष, हाँ, ऐसा विशेष स्वतो व्यावर्तक है। क्योंकि घट को हमें घटत्व से जानना है, मनुष्य को हमको मनुष्यत्व से जानना है, स्त्री को हमें स्त्रीत्व से जानना है, पिता को पितृत्व से जानना है, माता को मातृत्व जो धर्म है उससे उसको जानना है, विद्यार्थी को विद्यार्थित्व धर्म से जानना है। परंतु विशेष को विशेषत्व धर्म से जानने का जरूरत नहीं है, वो स्वतः व्यावर्त। क्यों स्वतः व्यावर्तक बोलना पड़ता है? मैंने क्या लगे? नहीं, विशेष को विशेषत्व से जानना बोलेंगे तो विशेषत्व को विशेषत्वत्व से जानना, विशेषत्वत्व को विशेषत्व। विशेषत्वत्व से जानना, ऐसा हो के अनवस्था हो जाएगी, अनवस्था दोष। अतः स्वतो व्यावर्तकत्वं स्वीकृतम विशेषे एवं। वो क्या करता है? नित्य द्रव्य वृत्तयो व्यावर्तका, ऐसा ही लक्षण है ना उसका। वो नित्य द्रव्य में रहता है और क्या वर्तक? व्यावर्तन करता है सबसे अलग। किसको? नित्य द्रव्य को परस्पर। अयम पृथ्वी परमाणु अन्यस्मात् पृथ्वी परमाणु परस्तात् भिन्नः कुतः? विशेषात्। शेषात्। तर्हि अयं विशेषः एतस्मात् विशेषात्, परमाणुद्वयेपि विशेषः अस्ति। तर्हि सः विशेषः तस्मात् विशेषात् भिन्नो वा न वा? भिन्न एव। तर्हि अनन्तरं विशेषत्वात् इति वक्तुं शक्यते वा चेत् न। विशेषात्। विशेषात् एव। विशेषस्तु स्वतः एव व्यावर्तकः, अपने को स्वयं ही दूसरे विशेष से अलग करके हमें दर्शाता है, इसलिए स्वतो व्यावर्तक है। यदि विशेष विशेषत्वं जाति ही स्वीक्रियते तर्हि विशेषस्य स्वतो व्यावर्तकत्वरूपं यत् स्वरूपं स्वकीयं स्वरूपं वर्तते, तस्य हानि। स्वस्य स्वरूपस्य हानिर्भवति, अतः विशेषत्वं जातिर्नास्ति, है ना। नित्य द्रव्य वृत्ति हो, जाति माने क्या? नित्यम एकम अनेक समवेतम तत्त्वम्। एवं नित्यम एकम अनेक समवेतम षड् जाति बाधक रहित भवेत्। षड् जाति बाधक रहित तो एतन्न भवति। जाते स्वरूप जाति बाधक संग्रहः इति अग्रे आगच्छति। ओके, तत्र एकः जाति बाधकः स्वरूप हानि, स्वरूप हानि रूप जाति बाधक बाधकः तत्र भवति, अतः विशेषत्वं जातिर्न। शेषः एव विशेषः एव। विशेषः एव स्वं स्वतः व्यावर्त्य व्यावर्तकः। दर्शयति, वो ही बोलते हैं यहाँ विशेषत्व जात्या विशेषाणां भेदानुमापकत्वे। एक विशेष दूसरे विशेष से अलग है क्योंकि विशेषत्वात्, ऐसा बोलेंगे तो विशेषाणां स्वतो स्वव्यावर्तकत्व भंगः स्यात्। अतः स्वतो व्यावर्तकत्व स्वरूप, हानि स्वतो व्यावर्तकत्व रूप स्वरूप हानि प्रसंगात् विशेषत्व। एते विशेषत्वं जातिः इति न स्वीक्रियते।
ओके, तो आगे एवंच। एवं च वैशेषिकैः प्रस्तुतो प्रस्तुतो नैयायिकैश्च अनुमतः अयं विशेषपदार्थः वेदान्तिमीमांसकादिभिश्च न स्वीक्रियते। विशेषपदार्थ हाँ, अच्छा, विशेष वेदांती वेदांती विषय और मीमांसा मीमांसकाः ये तत् नाङ्गीकुर्वन्ति विशेषम्। विशेषपदार्थस्वीकारेण न्यायवैशेषिकाणां किं प्रयोजनम् इति जिज्ञासायां सजातीयवस्तूनां परस्परभेदस्य अन्यथानु अन्यथा अन्यथा अनुपपत्या अनुपपत्या सजातीय वस्तु, देखो एक पृथ्वी सजातीय वस्तु है। ये अयम पृथ्वी परमाणु सहा भी पृथ्वी परमाणु सजातीय है। उन उन दोनों का हमको भेद बोलना है। भेद कैसे बोलेंगे उन दोनों का? विशेष पृथिवीत्वात् इति वक्तुं न शक्यते, यतोहि दोनों परमाणुद्वयमपि पृथिवी एव। अतः सजातीयवस्तूनां परस्परभेदस्य अन्यथा अनुपपत्या, नाम विशेषस्य अन्यथा विशेषं विना न उपपद्यते। अतः तेषां व्यावर्त व्यावर्तकरूपो विशेषः यद् परस्परभेदकरूपेण स्वीक्रियते इति समादधति, समाधानं यच्छति। तथा तथा क्यों ही न्याय वैशेषिकों ने स्वीकार किया? इसलिए स्वीकार किया क्योंकि ये न्याय नैयायिक और वैशेषिकों का ये स्वभाव है। ये क्या है, कौन है? न्याय वैशेषिक दर्शने पदार्थानां स्वरूपम अन्यून अनतिरिक्तत्वेन रूपेण प्रतिपाद्य। इसलिए इस शास्त्र को भेद शास्त्र ऐसा ही नाम है। अन्यून अनतिरिक्त मतलब एक पदार्थ दूसरे से न्यून भी नहीं है, अधिक भी नहीं है। ये इससे तद्दन अलग, ऐसा बोलते हैं ना, ऐसा। और द्रव्य है, द्रव्य भी गुण होता है, गुण है, गुण भी सामान्य हो जाता है, ऐसा नहीं है। अलग अलग किसी का लक्षण किसी में भी नहीं आता है, ऐसा बोलते हैं। इसलिए सर्वे पदार्थाः भिन्ना परस्परं भिन्नाः इति एतेषाम् अभिप्रायः। अतः एतस्य कृते भेदशास्त्रम् इत्येव नाम। एते तो वो ही बोलते हैं यहाँ पर। देखिए, तथा ही कैसे परस्पर नित्य पदार्थानां भेदः साध्यते, तथा हि वो बोलते हैं। घटपटा हाँ घटपटादीनाम् अनित्यवस्तूनां परस्परभेदः तत्तद्धर्मैः एव उपपद्यते। हाँ, एवं च घटपटादीनां भेदः, घटः पटात् भिन्नः कुतः? घटत्वात् हाँ, एवं च सजातीयानाम् अनित्यवस्तूनां च स सा सावयव सावयवत्वात् अवयवभेदेनैव तत्तद्भेदाः ज्ञायन्ते। यथा एकस्य हाँ, घटस्य कपालद्वयं घटान्तरस्य कपालद्वयात् भिद्यते इति कपालभेदेन घटभेदे उपपद्यते। एवं रूपेण घटभेदः उपपद्यते। भेदः उपपद्यते। एवं रूपेण द्रव्यस्यापि परमाणुद्वयभेदात् द्व्यणुकान्तरेभ्यो भेदः सा च पृथिवी हम्म, परमाण्वान्तरात् अपि भिद्यते। तत्र भेदक अर्थात् भेदानुमापकः विशेषः एव हम्म, हम्म। द्व्यणुकान्तरेभ्यो द्व्यणुकः भिद्यते, परमाणुः परमाण्वन्तरात् भिद्यते। तत्र भेदकः कः? ऋजद् विशेष एव। अग्रे इदानीं समवायः पाठनीयः खलु? आम्
तो येभिः सप्तपदार्थाः अङ्गीकृताः ते एव प्रोक्ताः द्रव्यगुणकर्मसामान्यविशेषः इति पञ्चपदार्थाः निरूपिताः। षष्ठः अयं पदार्थः समवायः। समवायः। सप्तमस्तु अभावः। भावानामेव अभावः वक्तुं शक्यते। अतः षड्भावपदार्थाः, सप्तमस्तु अभावः। एवञ्च भावः अभावः इत्येव द्विविधः पदार्थः। भावाः षट्, अभावः पुनः चतुर्विधः अथवा द्विविधः सोऽपि। संसर्गाभावः अन्योन्याभावः। तत्र क्रमप्राप्तः इदानीं समवायः। समवायः कः इति चेत् कश्चन सम्बन्धः, समवायसम्बन्धः इति खलु उच्यते। कोऽयं सम्बन्धः इति चेत् नित्यसम्बन्धः। समवायः नित्यसम्बन्धः, संयोगोऽपि एकः सम्बन्धः। अयं समवायः संयोगात् भिन्नः। संयोगः अनित्यसम्बन्धः, यदा अपेक्षितं संयुक्तं भवति। संयोगः विभागो भवति चेत् नष्टो भवति। अतः सः सम्बन्धः अनित्यसम्बन्धः। परन्तु समवायः नित्यसम्बन्धः। नित्यम् इति चेत् कोऽर्थः? उत्पत्तेः आरभ्य अन्तपर्यन्तं, नाशपर्यन्तं सहैव वर्तते, परन्तु तद्वयं सहैव वर्तते, परन्तु भिन्नं भिन्नम्। अतः तयोः सम्बन्धः वक्तव्यः। सम्बन्धः कयोः भवति? भिन्नयोः एव भवति। भिन्नौ एव द्वौ पदार्थौ परस्परं युक्तौ भवतः तयोः सम्बन्धः संयोगः न, अपि तु संयोगात् अतिरिक्तः। योऽयं संयोगात् अतिरिक्तः अन्यः सम्बन्धः नित्यरूपेण भवति, तत्कृते समवायः इति नाम। यथा अस्मिन् वस्त्रे श्वेतं रूपं वर्तते। वस्त्रं तु पदार्थः, द्रव्यं, पृथिवीद्रव्यं, पार्थिवद्रव्यं, गन्धो अस्ति खलु। अतः पृथिवीद्रव्ये तस्मिन् वस्त्रे श्वेतं रूपं वर्तते। सुगन्धः चेत् सुगन्धः वर्तते, दुर्गन्धः चेत् दुर्गन्धः वर्तते, सुरभिगन्धः अपि अस्ति। एकत्वं संख्या वर्तते, एकं वस्त्रं खलु। कदाचित् जिह्वया लिह्य पश्यामः चेत् कश्चन रसोऽपि लभ्येत। अतः रसस्यापि उपलब्धिर्भवति। रसः गुणः, रूपं गुणः। तन्तु न समवेतं यद् वर्तते तद्वस्त्रं तु द्रव्यं, पृथिवीद्रव्यं, पार्थिवद्रव्यं। पार्थिवद्रव्ये रूपाख्यः गुणः अस्ति। रूपं भिन्नं, वस्त्रं भिन्नम् इति तु ज्ञातं। तर्हि वस्त्रे रूपं वर्तते इत्यर्थः। वस्त्रे रूपं वर्तते चेत् केन सम्बन्धेन वर्तते? समवायसम्बन्धेन, संयोगेन इति वक्तव्यं। वक्तुं न शक्यते। कुतः? तस् वस्त्रात् रूपं पृथक् कर्तुं न शक्यते। नित्यं यस्य विभागः भवति तस्यैव संयोगः शक्यः। अतः संयोगो न। अतः संयोगः न, अपि तु कश्चन सम्बन्धः अस्ति। स च सम्बन्धः नित्यः, नित्यरूपेण विद्यमानः अयं सम्बन्धः नित्यसम्बन्धः। तत्कृते समवायः इति नाम। इति अयं विलक्षणः कश्चन सम्बन्धाख्यः भावपदार्थः। प्रथमं तु द्रव्यं, द्वितीयः गुणः, तृतीयः जातिः,
पदार्थः न सामान्यं द्रव्यगुण कर्म क्रिया चतुर्थः सामान्यम् पंचमः विशेषः ओके अयं षष्ठः सम्बन्धः वस्तुतः अस्ति अस्माकम् आचार्यैः पूर्वम् उक्तमासीत् विद्यन्ते चत्वारः एव पदार्थाः द्रव्य गुण कर्म सामान्य इति यतोहि पदानि चत्वारि द्रव्यवाचीनि गुणवाचीनि क्रियावाचीनि जातिवाचीनि अतः पदार्थाः चत्वारः एव तेषां पदार्थानां परस्परभेदकः एकः विशेषः एतेषां पदार्थानां सम्बन्धसाधकः समवायः पश्यतु द्रव्ये एव गुणः भवति द्रव्ये एव गुणोऽपि अस्ति जातिरपि अस्ति कर्म अपि अस्ति द्रव्ये एव गुणः अपि अस्ति द्रव्ये गुण कर्म अपि अस्ति सामान्यमपि वर्तते जातिरपि अस्ति द्रव्ये गुणः समवायेन द्रव्ये क्रिया समवायेन द्रव्ये जातिः समवायेन एतस्मिन्नेव द्रव्ये नित्यद्रव्ये पुनः विशेषः समवायेन अतः अयं तु सम्बन्धसाधकः चत्वारः पदार्थाः चत्वारि एव पदानि चत्वारि अतः पदार्थाः चत्वारः तेषां सम्बन्धसाधकत्वेन रूपेण समवायः भेदसाधकत्वेन रूपेण विशेषः इति षट् इत्येवं रूपेण अभवन् एतेषामेव भावानां न इति उच्यते चेत् अभावः अभावः इति कश्चन अभावः नास्ति द्रव्यस्य अभावः गुणस्य अभावः विशेषस्य अभावः जातेः अभावः इत्येव वक्तव्यम् अतः भावः न सिद्ध्यति चेत् अभावः न भवति अतएव अभावः भाव प्रतियोगिकः अभाव बोलना है तो उसके पहले भाव बोलना ही पड़ता है समवाय संबंध से तो अभावः न भवति समवाय संबंध से कैसे अभाव होता है भाई अगर अभाव छेव पदार्थ का है तो समवाय वक्तुं शक्यते खलु संयोगः यत्र अस्ति तत्र समवायः नास्ति भवत्येव खलु सर्वस्यापि अभावः भवति अतः एव उक्तं कुत्र नास्ति इति वक्तव्यं तदानीं शक्यते सो यद्यपि नित्यः विशेषोऽपि नित्यः एव समवायो नाम कश्चित् पदार्थः विद्यते इति सांख्यैः पातञ्जलैः रामानुजीयैः अद्वैतवेदान्तिभिश्च नाङ्गीक्रियते समवायः इति कश्चन पदार्थः येभिः कैश्चिद्भिरपि दार्शनिकैः नाङ्गीक्रियते नैयायिकैः एव अङ्गीक्रियमाणः अयम् कदाचित् द्वैतवेदान्तिनः अपि अङ्गीकुर्वन्ति अस्तु परन्तु वयं नाङ्गीकुर्मः अद्वैतवेदान्तिनः अपि नाङ्गीकुर्वन्ति साङ्ख्याः अपि नाङ्गीकुर्वन्ति मीमांसकाः अपि न न्यायवैशेषिकनये तु समवायनामकः द्रव्य गुण कर्म सामान्य विशेषे विलक्षणः कश्चित् पदार्थः द्रव्ये गुणे कर्म सामान्य विशेषे सर्वत्रापि विद्यमानरूपेण एकः समवायः विलक्षणः अङ्गीक्रियते सः सम्बन्धरूपेण अङ्गीक्रियते अतः विलक्षणः इत्युक्तम्